ॐ नमो भगवते महापाशुपताय तुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्धताय सर्वाङ्गरक्तकाय भिन्नजनचयनप्रख्याय श्मशानवेतालप्रियाय सर्वविघ्ननिकृन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजपादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्नित्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणपाशाय रुद्रशूलाय ज्वलज्जिहाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागाक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हुङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदाय फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्याय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कंकालास्त्राय फट् पिच्छिकास्त्राय फट् शूरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पीलीपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मन्त्रास्त्राय फट् शाकिन्यास्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नमो अस्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौ नरसिंहास्त्राय फट् त्वष्टास्त्राय फट् सर्वास्त्राय फट् नन् फट् वं फट् पं फट् फं फट् मं फट् श्रीं फट् पें फट् भूं फट् भुवः फट् स्वः फट् महः फट् जनः फट् तपः फट् सत्य फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् डुं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्य फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् ऋङ्कारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गौं गां फट् स्त्रौं स्त्रौं फट् हों हों फट् भ्रामय भ्रामय फट् संतापय संतापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् सञ्जीवय सञ्जीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट् ॐ नमो भगवते महापाशुपताय तुलबलवीर्यपराक्रमाय
त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्धताय सर्वाङ्गरक्तकाय भिन्नजनचयनप्रख्याय श्मशानवेतालप्रियाय सर्वविघ्ननिकृन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजपादाय तस्मिन् सिद्धाय वेतालमित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्नित्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणपाशाय रुद्रशूलाय ज्वलज्जिहाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागाक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हुङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदाय फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्याय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कंकालास्त्राय फट् पिच्छिकास्त्राय फट् शूरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पीलीपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मन्त्रास्त्राय फट् शाकिन्यास्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नमो अस्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौ नरसिंहास्त्राय फट् त्वष्टास्त्राय फट् सर्वास्त्राय फट् नं फट् वं फट् पं फट् फं फट् मं फट् श्रीं फट् पें फट् भूं फट् भुवः फट् स्वः फट् महः फट् जनः फट् तपः फट् सत्य फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् डुं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्य फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् ऋङ्कारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गौं गां फट् स्त्रौं स्त्रौं फट् हौं हौं फट् भ्रामय भ्रामय फट् संतापय संतापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् सञ्जीवय सञ्जीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट्। ॐ नमो भगवते महापाशुपताय तुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्धताय सर्वाङ्गरक्तकाय
भिन्नजनचयन प्रख्याय श्मशान वेताल प्रियाय सर्वविघ्न निकृन्तन रताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजपादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्नित्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणपाशाय रुद्रशूलाय ज्वलज्जिहाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागाक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हुङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदाय फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्याय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कंकालास्त्राय फट् पिच्छिकास्त्राय फट् शूरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पीलीपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मन्त्रास्त्राय फट् शाकिन्यास्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नमो अस्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौ नरसिंहास्त्राय फट् त्वष्टास्त्राय फट् सर्वास्त्राय फट् नं फट् वं फट् पं फट् फं फट् मं फट् श्रीं फट् पें फट् भूं फट् भुवः फट् स्वः फट् महः फट् जनः फट् तपः फट् सत्य फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् डुं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्य फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् ऋङ्कारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गौं गां फट् स्त्रौं स्त्रौं फट् हौं हौं फट् भ्रामय भ्रामय फट् संतापय संतापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् सञ्जीवय सञ्जीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट्। ॐ नमो भगवते महापाशुपताय तुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्धताय सर्वाङ्गरक्तकाय भिन्नजनचयनप्रख्याय श्मशानवेतालप्रियाय सर्वविघ्ननिकृन्तनरताय
सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजपादाय तस्मिन् सिद्धाय वेतालमित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्नित्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणपाशाय रुद्रशूलाय ज्वलज्जिहाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागाक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हुङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदाय फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्याय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कंकालास्त्राय फट् पिच्छिकास्त्राय फट् शूरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पीलीपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मंत्रास्त्राय फट् शाकिन्यास्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नमो अस्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौ नरसिंहास्त्राय फट् त्वष्टास्त्राय फट् सर्वास्त्राय फट् नन् फट् वं फट् पं फट् फं फट् मं फट् श्रीं फट् पें फट् भूं फट् भुवः फट् स्वः फट् महः फट् जनः फट् तपः फट् सत्य फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् डुं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्य फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् ऋंकारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गौं गां फट् स्त्रौं स्त्रौं फट् हों हों फट् भ्रामय भ्रामय फट् संतापय संतापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् संजीवय संजीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट्। ॐ नमो भगवते महापाशुपताय तुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्धताय सर्वाङ्गरक्तकाय भिन्नजनचयनप्रख्याय श्मशानवेतालप्रियाय सर्वविघ्ननिकृन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजपादाय तस्मिन् सिद्धाय
वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्नित्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणपाशाय रुद्रशूलाय ज्वलज्जिहाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागाक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हुङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदाय फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्याय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कंकालास्त्राय फट् पिच्छिकास्त्राय फट् शूरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्तिस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पीलीपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मन्त्रास्त्राय फट् शाकिन्यास्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नमो अस्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौ नरसिंहास्त्राय फट् त्वष्टास्त्राय फट् सर्वास्त्राय फट् नन् फट् वं फट् पं फट् फं फट् मं फट् श्रीं फट् पें फट् भूं फट् भुवः फट् स्वः फट् महः फट् जनः फट् तपः फट् सत्य फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् डुं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्य फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् ऋङ्कारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गौं गां फट् स्त्रौं स्त्रौं फट् हौं हौं फट् भ्रामय भ्रामय फट् सन्तापय सन्तापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् सञ्जीवय सञ्जीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट्। ॐ नमो भगवते महापाशुपताय तुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्धताय सर्वाङ्गरक्तकाय भिन्नजनचयनप्रख्याय श्मशानवेतालप्रियाय सर्वविघ्ननिकृन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजपादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय
सूर्यसोमाग्नित्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणपाशाय रुद्रशूलाय ज्वलज्जिहाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागाक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हुङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदाय फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्याय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कंकालास्त्राय फट् पिच्छिकास्त्राय फट् शूरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पीलीपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मंत्रास्त्राय फट् शाकिन्यास्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नमो अस्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौ नरसिंहास्त्राय फट् त्वष्टास्त्राय फट् सर्वास्त्राय फट् नन् फट् वं फट् पं फट् फं फट् मं फट् श्रीं फट् पें फट् भूं फट् भुवः फट् स्वः फट् महः फट् जनः फट् तपः फट् सत्य फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् डुं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्य फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् ऋङ्कारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गौं गां फट् स्त्रौं स्त्रौं फट् हों हों फट् भ्रामय भ्रामय फट् संतापय संतापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् संजीवय संजीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट्। ॐ नमो भगवते महापाशुपताय तुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्धताय सर्वाङ्गरक्तकाय भिन्नजनचयनप्रख्याय श्मशानवेतालप्रियाय सर्वविघ्ननिकृन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजपादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्नित्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणपाशाय
रुद्रशूलाय ज्वलज्जिहाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागाक्षयकारिणे। ॐ कृष्णपिङ्गलाय फट् हुङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदाय फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्याय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कंकालास्त्राय फट् पिच्छिकास्त्राय फट् शूरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पीलीपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मंत्रास्त्राय फट् शाकिन्यास्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नमो अस्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौ नरसिंहास्त्राय फट् त्वष्टास्त्राय फट् सर्वास्त्राय फट् नं फट् वं फट् पं फट् फं फट् मं फट् श्रीं फट् पें फट् भूं फट् भुवः फट् स्वः फट् महः फट् जनः फट् तपः फट् सत्य फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् डुं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्य फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् ह्रूङ्कारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गौं गां फट् स्त्रौं स्त्रौं फट् हों हों फट् भ्रामय भ्रामय फट् संतापय संतापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् संजीवय संजीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट्।